श्रीगुरुभ्यो नमः श्रीसीतारामाभ्यां नमः श्रीमद्वाल्मीकिरामायणं बालकाण्डमु मदटिसर्गमु संक्षिप्तरामायणम् ॐ तपस्वाध्यायनिरतं तपस्वी वरम् नारदं परिपप्रच्छकिर्मुनिपुङ्गवं कोन्वस्मिन् साम्प्रतं लोके गुणवान् कश्च वीर्यवान् धर्मज्ञश्च कृतज्ञश्च सत्यवाक्यो दृढव्रतः चारित्रेण च युक्तः सर्वभूतेषु कोहितः विद्वान् कः समर्थश्च कश्चैकप्रियदर्शनः आत्मवान् को जितक्रोधो को न सूयकः कस्य देवाश्च जातरोषस्य संयुगे एतदिच्छाम्यहं श्रोतुं परं कौतूहलं हिमे महर्षेत्वं समर्धोऽसि विधं नरम् श्रुत्वा चैतत्रिलोकज्ञो वाल्मीकीर्नारदो वचः श्रूयतामिति चामन्त्र प्रहृष्टो वाक्यमब्रवीत् बहवो दुर्लभाश्चैव ये त्वया कीर्तिता गुणाः मुने वक्ष्याम्यहं बुद्ध्वा तैर्युक्तश्रूयतां नरः इक्ष्वाकुवंशप्रभवो रामो नामजनैः श्रुतः नियतात्मा महावीर्यो धृतिमान् धृतिमान् वशी बुद्धिमान् नीतिमान् वाग्मी श्रीमान् शत्रुनिबर्हणः विपुलां सो महाबाहुः कम्बुग्रीवो महाहनुः महोरस्को महेश्वासो गूढजत्रुरविन्दमः आजानुबाहुः सुशिराः सुललाटस्सुविक्रमः समः समविभक्ताङ्गः स्निग्धवर्णप्रतापवान् पीनवक्षा विशालाक्षो लक्ष्मीवान् शुभलक्षणः धर्मज्ञः सत्यसन्धश्च प्रजानां च हिते रतः यशस्वी यशस्वीज्ञानसम्पन्नः शुचिर्वस्य समाधिमान् प्रजापतिसमश्रीमान् धाता रिपुनिषूदनः रक्षिता जीवलोकस्य धर्मस्य परिरक्षिता रक्षिता स्वस्य धर्मस्य स्वजनस्य च रक्षिता वेदवेदाङ्गतत्त्वज्ञो धनुर्वेदे च निष्ठितः सर्वशास्त्रार्थतत्त्वज्ञः स्मृतिमान् प्रतिभानवान् सर्वलोकप्रियः साधुः विचक्षणः सर्वदाभिगतः सद्भिः समुद्रैव सिन्धुभिः आर्यः सर्वसमश्चैव सदैव प्रियदर्शनः स च सर्वगुणोपेतः कौसल्यानन्दवर्धनः समुद्र इव गाम्भीर्ये हिमवाणि वा विष्णुना सदृशो वीर्ये सोमवत्प्रियदर्शनः कालाग्निसदृशक्रोधे क्षमया पृथिवीसमः धनधेन समस्त्यागे सत्ये धर्मयुवापरः तमेवं गुणसम्पन्नम् रामं सत्यपराक्रमं ज्येष्ठं श्रेष्ठगुणैर्युक्तं प्रियं धशरदः सुतं प्रकृतीनां हितैर्युक्तं प्रकृतिप्रियकाम्यया यौवराज्येन संयोक्तुम् ऐच्छत्प्रीत्या महीपतिः तस्याभिषेकसंभारान् दृष्ट्वा भार्याधकैकयी पूर्वं दत्तवरा देवी वरमेनम् अयाचता विवासनं च रामस्य भरतस्याभिषेचनं ससत्यव च राज्राजा धर्मपाशेन संयतः विवासया माससुतं रामं दशरथप्रियं स जगामवनं वीरः प्रतिज्ञाम् अनुपालयन् पितुर्वचननिर्देशात् कैकेय्याप्रियकारणात् तं व्रजं प्रियो भ्राता लक्ष्मणोऽनुजगामः स्नेहाद्विनयसम्पन्नः सुमित्रानन्दवर्धनः भ्रातरं दयितो भ्रातुः सोभ्रात्रमनुदर्शयन् रामस्य दयिता भार्या नित्यं प्राणसमाहिता जनकस्य कुले जाता देवमायेव निर्मिता सर्वलक्षणसम्पन्ना नारीणाम्बुत्तमावधूः सीताप्यनुगता रामं शशिनं रोहिणी यधा पौरैरनुगतो दूरं पित्रा दश्रदेन च श्रृङ्गिबेरपुरे सूतं गङ्गाकुले व्यसर्जयतु गुहमासाध्यधर्मात्मा निषादाधिपतिं प्रियं गुहेन सहितो रामो लक्ष्मणेन च सीतया ते वनेन वनं गत्वा नदीस्तीर्त्वा बहूदकाः चित्रकूटमनुप्राप्य भरद्वाजस्य शासनात् रम्यमावसधं कृत्वा रममाना वनेत्रयः देवगन्धर्वसङ्काशाः तत्र ते न्यवसन् सुखं चित्रकूटं गते रामे पुत्रशोकातुरस्तधा राजा दशरथ स्वर्गं जगामविलपन्सुतम् मृते तु तस्मिन् भरतो वसिष्ठप्रमुखैर्द्विजैः नियुज्यमानो राज्ञाया नैच्यद्राज्यं महाबलः स जगामवनं वीरो रामपादप्रसादकः गत्वा तु सुमहात्मानं रामं सत्यपराक्रमम् अयाचद्भ्रातरं रामम् आर्यभावपुरस्कृतः त्वमेव राजा धर्मज्ञः इति रामं वचो ब्रवेत् रामोऽपि परमोदारः सुमुखः सुमहायशाः न चेतत्पितुरादेशात् राज्यं रामो महाबलः पादुकेचास्य राज्याय न्यासं दत्त्वा पुनः पुनः निवर्तयामासतो भरतं भरताग्रजः सकामम् अनवाप्यैव रामपादा उपस्पृशन् नन्दिग्रामे करोत्राज्यं रामा गते तु भरते श्रीमान् सत्यसन्धोजितेन्द्रियः रामस्तु पुनरालक्ष्य नागरस्य जनस्य च गमानमेकाग्रो दण्डकान् प्रविवेशः प्रविश्यतु महारण्यं रामो राजीवलोचनः विराधं राक्षसं हत्वा शरभङ्गं ददृश्यः सुतीक्ष्णं च प्यगस्थं च अगस्त्यभ्रातरं तथा अगस्त्यवचनाश्चैव जग्राहैन्द्रं शरासनं खड्गं च परमः प्रीतः तूणी चाक्षयसायकौ वनतस्तस्य रामस्य वने वनचरैः सह ऋषयोभ्यागमन् सर्वे वदा यासुरक्षसां स तेषां प्रति राक्षसानां तथा वने प्रतिज्ञातश्च रामेण वदः संयति रक्षसां ऋषीणामग्निकल्पानां दण्डकारण्यवासिनां तेन तत्रैव वसता जनस्थाननिवासिनी विरूपिता शूर्पनखा राक्षसी कामरूपिणी ततशूर्पनखावाक्यात् उद्युक्तान् सर्वरक्षसान् करं त्रिशिरसं चैव दूषणं चैव राक्षसं निजघानरणे रामः तेषां चैव पदानुगान् वने तस्मिन् निवसता जनस्थाननिवासिनां रक्षसां निहतान्यासन् सहस्राणि चतुर्दश ततो ज्ञातिवधं श्रुत्वा रावणक्रोधमूर्च्छितः सहायं वरयामास मारीचं नाम राक्षसं वार्यमानः सुभुशो मारीचेन स रावणः न विरोधो बलवता क्षमो रावणतेन ते अनाधृत्यतु तद्वाख्यं रावणः कालचोदितः जगामसः मारीचः तस्याश्रमपदं तथा तेन मायाविनादूरम् अपवाह्यनृपात्मजो जहारभार्यां रामस्य गृध्रं हत्वा जटायुषं गृध्रं च निहितं दुष्ट्वा हृतां श्रुत्वा च मैथिलीं राघवः विललापाकुलेन्द्रियः ततस्तेनैव शोकेन गृध्रं दग्ध्वा जटायुषं मार्गमानो वने सीतां राक्षसं ददर्श्यः कबन्धं नामरूपेण विकृतं घोरदर्शनं तं निहत्य महाबाहुः ददाहस्वर्गतश्च सः स चास्य कथयामास शभरीं धर्मचारिणीं श्रमणीं धर्मनिपुणाम् अभिगच्छेति राघव सोऽभ्यगच्छन् महातेजाः शबरीं शत्रुसूदनः शभर्याः पूजितः सम्यक् रामो दशरथात्मजः पम्पातीरे हनुमत सङ्गतो वानरे नः हनुमद्वचनाश्चैव सुग्रीवेन समागतः सुग्रीवाय च तत्सर्वं शंसद्रामो महाबलः आदितः सद्यथा वृत्तं सीतायाश्च विशेषतः सुग्रीवश्चापि तत्सर्वं श्रुत्वा रामस्य वानरः चकारसख्यं रामेण प्रीतश्चैवाग्निसाक्षिकम् ततो वानरराजेन वैरानुकधनं प्रति रामाया वेदितं सर्वं प्रणया दुःखितेन च प्रतिज्ञातं च रामेण तदा वालिवधं प्रति वालिनश्च फलं तत्र कथयामास वानरः सुग्रीवशङ्कितश्चासि नित्यं वीर्येण राघवे राघवप्रत्ययार्धं तु दुन्दुभेखायमुत्तमं दर्शयामास सुग्रीवो महापर्वतसन्निभम् उस्मयित्वा महाबाहुः प्रेक्ष्यशास्थितिमहाबलः पादाङ्गुष्ठेन चिक्षेप सम्पूर्णं दशयोजनं बिभेद च पुनस्थालान् सप्तैकेन गिरिं रसातलं चैव जनयन्प्रत्ययं तथा ततः प्रीतमनास्थ्येन विश्वस्तस्समहाकपिः किष्किन्धां रामसहितो जगामच गुहां तदा ततो गर्जत् हरिवरः सुग्रीवो हेमपिङ्गलः तेन नादेन महता निर्जगामहरीश्वरः हनुमान्यतदातारां सुग्रीवेन समागतः निजघान च तत्रैनं शरैनैकेन राघवः ततः सुग्रीवव वचनात् हत्वा वालिनमाहवे सुग्रीवमेव वा तद्राज्ये रागवः प्रत्यपादयतु स च सर्वान् समानीय वानरान् वानरर्षभः दिशः प्रस्थापयामास दिदृक्षुर्जनकात्मजां ततो गृध्रस्य वचनात् सम्पातेर्हनुमान् बली शतयोजनविस्तीर्णम् पुप्लुवेलवनार्णवं तत्र लङ्कां समासाध्य पुरीं रावणपालितां ददर्श्यसीतां ध्यायन्तीम् अशोकवनिकां गतां निवेदयित्वाभिज्ञानं प्रवृत्तिं च निवेद्य च समाश्वास च वैदेहीं मर्धयामासतोरणं पञ्चसेनाग्रगान् हत्वा सप्तमन्त्रिसुतानपि शूरमक्षं च निष्पिक्ष्य ग्रहणं समुपागमतो अस्त्रेणोन्मुक्तमात्मानं ज्ञात्वा पैतामहाद्वरात् मर्शयन् राक्षसान् वीरो यन्त्रिणस्तान्यदृच्छया तथो दग्ध्वा पुरीं लङ्कां ऋते सीतां च मैथिलीं रामाय प्रियमाख्यातुं पुनरायान्महाकपिः सोऽभिगम्य कृत्वा रामं प्रदक्षिणं न वेदयदमेयात्मा दृष्ट्वा सीतेति तत्त्वतः ततः सुग्रीवसहितो गत्वा तीरं महो समुद्रं क्षोभयामास शरैरादित्यसन्निभैः दर्शयामास चात्मानं समुद्रसरितां पतिः समुद्रवचनाश्चैव नलं सेतुमकारयतु तेन गत्वा पुरीं लङ्कां हत्वा रावणमाहवे रामसीतामहनुप्राप्य परां व्रीडामुपागमतो तामुवाच ततो रामः परुषं जनसंसदी अमृष्यमाना सा सीता विवेशज्वलनं सती ततोऽग्निवचनात् सीतां ज्ञात्वा विगतकल्मषां बभौ रामः सम्प्रहृष्टः पूजितः सर्वदैवतैः कर्मणा तेन महता त्रैलोक्यं सचराचरं सदेवर्षिघनं तुष्टं राघवस्य महात्मनः अविशिष्य च लङ्कायां राक्षसेन्द्रं विभीषणं कृतकृत्यस्सधा रामो विज्वरः प्रमोदः देवताभ्यो वरं प्राप्य समुत्थाभ्य च वानरान् अयोध्यां प्रस्थितो रामः पुष्पकेन सुहृद्वृतः भरद्वाजाश्रमं गत्वा रामसच्च पराक्रमः भरतस्यान्तिकं रामो हनुमन्तं विसर्जयतु पुनराख्यायिकां जल्पन् सुग्रीवसहतस्य सः पुष्पकं तत्समारुह्य नन्दिग्रामं ययौ तधा नन्दिग्रामे जटां हित्वा भ्रातृभिः रामसीतामनुप्राप्य राज्यं पुनरवाप्तवान् प्रहृष्टो मुदितो लोकः तुष्टपुष्टसुधार्मिकः निरामयो हि रोगश्च दुर्भिक्षभयवर्जितः न पुत्रमरणं किञ्चित् द्रक्ष्यन्ति पुरुषाः क्वचित् नार्यश्चाविधवा नित्यं भविष्यन्ति पतिव्रताः न चाग्निजं भयं किञ्चित् नाप्सुमज्झन्ति जन्तवः न ना वातजं भयं किञ्चित् नापि ज्वरकृतं तदा न चापि क्षुद्भयं तत्र नतस्करभयं तदा नगराणि च राष्ट्राणि धनधान्यितानि च नित्यं प्रमुदिता सर्वे यथा कृतयुगे तथा अश्वमेधस्य तैरिष्ट्वा तदा बहुसुवर्णकैः गवां कोटयितं दत्वा विद्वद्भ्यो विधिपूर्वकम् असङ्केयं धनं दत्वा ब्राह्मणेभ्यो महायशाः राजवंशान् शतगुणान् स्थापयिष्यति राघवः चातुर्वर्ण्यं च लोकेऽस्मिन् स्वे स्वे धर्मे नियोक्ष्यति दशवर्षसहस्राणि दशवर्षशतानि च रामो राज्यमुपासित्वा ब्रह्मलोकं प्रयास्यति इदं पवित्रं पापघ्नं पुण्यं वेदैश्च सम्मितं यः पटे ध्रामचरितं सर्वपापैः प्रमुच्यते यहत आख्यान आयुष्यम पठन रायण नर सपुत्रपौत्रस्गन प्रेतस्वर्गे महीयते पटन द्विजो वृशवत्व सैत्षद्रियो भूमिपतिवीया वनिकजन पण्यफलिया जनश्चूद्रोपत्मीया पठन द्विजो वृशवत्व सैत्षत्रि भूमिपति या वनिक जन पण्य फलत्वमीयात् जनश्च शूद्रोऽपि महत्वमीयात् फटन् द्विजो वा वृषभत्वमीयात् शाक्षद्रियो भूमिपतित्वमीयात् वनिक जन पण्य फलत्वमीयात् जनश्च शूद्रोऽपि महत्वमीयात् इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये बालकाण्डे प्रथमः सर्गः